शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। माला सुधा कुंभ विबोध मुद्रा विद्या विराजत करवारि जाताम् अपार कारुण्य सुधाम्बुराशिं श्री शारदाम्बां प्रणतोऽस्मि नित्यम्। वक्तारमासाद्य यमेव नित्या सरस्वती स्वार्थ समन्वितासीत् निरस्तदुस्तर्क कलङ्कपङ्का नमामि तं शङ्करमर्चिताङ्घ्रिम्। शास्त्राब्धिपारदृश्वानं संगहीनं तपोनिधिं भजे श्रीभारतीतीर्थगुरुं भद्रौघदायकम्। परशिवावताराः जगद्गुरु श्रीमदाद्यशङ्कर भगवत्पूज्यपादाचार्याः इतः 1200 प्राक् भारतदेशस्य केरलेषु पूर्णानदीतटे कालट्याख्ये भूसुराग्रहारे आर्याम्बा शिवगुरुवाख्ययोः पुण्यदम्पत्योः पुत्रत्वेन अवातरन्। ते स्वस्य 8मे एव वयसि सर्वानपि वेदान् अध्यगीषत। ततः स्वमातुः आर्याम्बायाः अनुज्ञामवाप्य नर्मदानदीतटे तपस्यतः जगद्गुरु श्रीमद्गोविन्दभगवत्पूज्यपादाचार्यान् गुरुत्वेन अशिश्रियन्। तेभ्यः पारिव्राज्यं प्रणवमहावाक्योपदेशादिकञ्च अलप्सत। ततः स्वस्य 12 एव वयसि सर्वाण्यपि शास्त्राणि अध्यैषत। ततः जगद्गुरु श्रीमद्गोविन्दभगवत्पूज्यपादाचार्याणाम् अनुज्ञया बदरीक्षेत्रं गत्वा तत्र ब्रह्मविद्भिः साकं बहुधा ब्रह्मविचारं कृत्वा प्रस्थानत्रयमिति प्रथितानां भगवद्गीता दशोपनिषत् ब्रह्मसूत्राणाम् अद्वैतसिद्धान्तस्फोरकाणि निखिलसुधीजनाभिष्टुतानि अनवद्यानि भाष्याणि व्यररचन्। तद्वत् उपदेशसाहस्री विवेकचूडामण्यादीन् नैकान् प्रकरणग्रन्थान् उपनिबबन्धुः तथा गणेशपञ्चरत्न सौन्दर्यलहरी शिवानन्दलहर्यादीनि नैकानि रमणीयानि स्तोत्राणि उपन्यभांसुः। ततः त्रिः समग्रे भारते देशे संचारं विधाय वेदविरुद्ध मतावलम्बिनो जनान् वादे व्यजेषत। सनातन वैदिकधर्मम् औपनिषदम् अद्वैतसिद्धान्तञ्च सर्वत्र प्राचारयन् काश्मीरदेशे सर्वज्ञपीठम् अध्यरुक्षन् सनातन वैदिकधर्मस्य सार्वदिकप्रचाराय भारतस्य पूर्व दक्षिण पश्चिम उत्तरासु चतसृषु दिक्षु पुरी शृंगेरी द्वारका बदरी क्षेत्रेषु क्रमेण गोवर्धनपीठ शारदापीठ कालिकापीठ ज्योतिष्पीठाख्यानि 4 आम्नायपीठानि प्रत्यतिष्ठिपन्। तेषु स्वशिष्येषु मुख्यान् हस्तामलकाचार्य सुरेश्वराचार्य पद्मपादाचार्य तोटकाचार्याख्यान् क्रमेण अधिपतित्वेन न्ययूयुजन्।
ततः स्वस्य 32तमे वयसि केदारक्षेत्रं गत्वा तत्र सर्वानपि शिष्यान् अनुगृह्य सशरीराः एव नैजं स्थानं कैलासाख्यं प्रपेदिरे। अवतीर्णश्च कालट्याम् केदारेऽन्तर्हितश्च यः चतुष्पीठप्रतिष्ठाता जयताच्छङ्करो गुरुः। जगद्गुरु श्रीमत् शंकर भगवत्पूज्यपादाचार्याः दक्षिणस्यां दिशि शृङ्गगिरिक्षेत्रे दक्षिणाम्नाय शारदापीठं प्रतिष्ठाप्य स्वशिष्येषु ज्ञानेन वैदुष्येण वयसा च वृद्धान् वार्तिककारान् जगद्गुरु श्रीमत् सुरेश्वराचार्यान् अस्य पीठस्य प्रथमाधिपतित्वेन न्ययुञ्जत। तदनन्तरं जगद्गुरु श्रीमद्विद्यातीर्थ, श्रीमद्विद्यारण्य, श्रीमत्सच्चिदानन्दभारती, श्रीमन्नृसिंहभारती, श्रीमत्सच्चिदानन्दशिवाभिनव नृसिंहभारती, श्रीमच्चन्द्रशेखरभारती, श्रीमदभिनवविद्यातीर्थ महास्वामी प्रभृतिभिः महामहिममण्डितैः जगद्गुरुवरेण्यैः अधिष्ठितं सत् इदं पीठम् अद्यापि अविच्छिन्नया गुरुपरम्परया विराजते। एतत् पीठम् अधितस्थिवांसः सर्वेपि जगद्गुरवः सर्वातिशायि महिमसम्पन्नाः सकलशास्त्रनदीष्णाः तपोनिधयः श्रौतस्मार्त सदाचार परिपालन धुरन्धराः प्रत्यहं भगवन्तं चन्द्रमौळीश्वरं भगवतीं शारदा परमेश्वरीं च सम्पूजयन्तः तत्सन्निधौ सर्वेषामपि आस्तिकजनानां योगक्षेमौ प्रार्थयमानाः जिज्ञासून् यथायोग्यं धर्मतत्त्वं ब्रह्मतत्त्वं च प्रबोधयन्तः सकल जगदभिवन्द्याः विराजन्ते। जगद्गुरु श्रीमत् शंकर भगवत्पूज्यपादाचार्याः विवेकचूडामणि ग्रन्थे आरम्भे दुर्लभं त्रयमेवैतत् दैवानुग्रहहेतुकं मनुष्यत्वं मुमुक्षुत्वं महापुरुषसंश्रयः इति अकथयन् अस्मिन् जगतीतले मनुष्यत्वं नाम मनुष्यजन्म, मुमुक्षुत्वं नाम मोक्षेच्छा, महापुरुषसंश्रयः महात्मनां दैवांशसम्भूतानाम् अनुग्रहः इतीदं पदार्थत्रयम् अत्यन्तं दुर्लभम्। इदं पदार्थत्रयं भगवतः कृपाम् अनेकजन्मकृत सुकृतपरिपाकञ्च विना दुर्लभम् इति अस्य श्लोकस्य आशयः। अथ कस्यचित् मनुष्यजन्म प्राप्तवतः अनेकजन्मकृत सुकृतवशात् मुमुक्षुत्वं सम्प्राप्तस्यापि पुरुषस्य मोक्षमार्ग उपदेष्टुः सद्गुरोः लाभः सुलभतया न स्यात्। मोक्षप्राप्त्यर्थं ब्रह्मज्ञानम् अवाप्तव्यं, ब्रह्मज्ञानावाप्त्यर्थं ब्रह्मविचारः कर्तव्यः। ब्रह्मविचारश्च गुरुमन्तरा कर्तुं नैव शक्यते। ब्रह्मविचारस्य अत्यन्तं गम्भीरत्वात्। अतः ब्रह्मविचारार्थम् अवश्यं
ब्रह्मनिष्ठः सद्गुरुः अस्माभिः आश्रयणीयः। अतएव श्रुतिरपि परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्वेदमायान् नास्त्य कृतः कृतेन तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत् समित्पाणिश्रोत्रियं ब्रह्मनिष्ठम्। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत क्षुरस्य धारा निशिता दुरत्यया दुर्गं पथस्तत्कवयो वदन्ति इति। स्मृतिरपि तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः इत्युपदिशति। अतः ब्रह्मविचारार्थम् अवश्यं गुरुः अस्माभिः आश्रयणीयः। गुरूपसदनपूर्वकं ब्रह्मविचारः कर्तव्यः। तदानीं तादृशः ब्रह्मविचारः फलेग्रहिर्भवति। परन्तु महापुरुषसंश्रयः केनचिदेव अनेकजन्मकृत सुकृतवता पुरुषेण अवाप्तुं शक्यते। अतः महापुरुषसंश्रयः अत्यन्तं दुर्लभः इति भगवत्पादैः अभ्यधायि। महापुरुषस्य सद्गुरोः लक्षणानि शास्त्रे अभिहितानि। मातृतः पितृतः शुद्धः शुद्धभावो जितेन्द्रियः सर्वागमानां सारज्ञः सर्वशास्त्रार्थतत्त्ववित् परोपकारनिरतः जपपूजादितत्परः अमोघवचनशान्तः वेदवेदाङ्गपारगः योगमार्गानुसन्धायी देवता हृदयङ्गमः इत्यादिगुणसम्पन्नः गुरुरागमसम्मतः इति। अस्मिन् कलियुगे एतादृश लक्षणलक्षितः सद्गुरुः कुत्र अस्माभिः अवाप्तुं शक्यते इति प्रश्ने निश्चप्रचम् अस्माभिः वक्तुं शक्यते। दक्षिणाम्नाय शृङ्गेरी शारदापीठे 36तमाः जगद्गुरवः श्री श्री भारतीतीर्थमहास्वामिनः उक्तलक्षणविशिष्टाः अस्माभिः द्रष्टुं शक्यन्ते इति। वदनविधुतसूर्यं शुद्धचित्तैकधार्यं श्रितनगजनिभार्यं विस्मयापादिकार्यं निखिलविदितवीर्यं धर्मसन्त्राणधुर्यं त्रिभुवनगुरुवर्यं भारतीतीर्थमीडे। जगद्गुरु श्री श्री भारतीतीर्थमहास्वामिनः अस्मद्गुरवः अस्य दक्षिणाम्नाय शृङ्गेरी शारदापीठस्य 36तमाः अधिपतयो भूत्वा सनातनवैदिकधर्मं श्रौतस्मार्त सदाचारं परिपालयन्तः सर्वानपि शिष्यजनान् अनुगृह्णन्तः सकलशास्त्रनदीष्णाः जिज्ञासून् यथायोग्यं धर्मतत्त्वं ब्रह्मतत्त्वं च प्रबोधयन्तः भगवतीं शारदापरमेश्वरीं भगवन्तं श्रीमच्चन्द्रमौळीश्वरं च
सम्पूजयन्तः तत्सन्निधौ निखिलास्तिकजनतायाः योगक्षेमौ प्रार्थयमानाः निखिललोकवन्द्याः विराजन्ते। चरीकृतीति बन्धनं यदीयशब्दवैखरी सरी स्मरीति शङ्करार्यवाक्कतिश्च यः समोः। चरीकृतीति बन्धनं यदीयशब्दवैखरी सरी स्मरीति शङ्करार्यवाक्कतिश्च यः समोः। बरीभरीति भारतीं स्वरान्नि मानसे जयः स भारती सुतीर्थको जगद्गुरुर्गतिर्मम। बरीभरीति भारतीं स्वरान्नि मानसे जयः स भारती सुतीर्थको जगद्गुरुर्गतिर्मम। स भारती सुतीर्थको जगद्गुरुर्गतिर्मम। स भारती सुतीर्थको जगद्गुरुर्गतिर्मम। स भारती सुतीर्थको जगद्गुरुर्गतिर्मम। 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 वन्दे